उत्तरायणे वसन्त ऋतौ मासो पूर्णमासे चैत्रमासे शुक्लपक्षस्यां चतुर्दश्यां तिथौ अद्यां चतुर्दश्यां तिथौ कृत्तिका रोहिणीनामध्ये नक्षत्रे रोहिणीनामध्ये नक्षत्रे मीनराशौ स्थिते श्री भास्करे वृषराशौ स्थिते श्री चन्द्रमसे एवं यथास्थाने अवस्थितेषु भौमादि ग्रह योग लग्न करण मुहूर्तकांशकेषु एवं विधि विशेषण विशिष्टायां पुण्यायां शुभपुण्यतिथौ मम यजमानस्य नावस्य उत्तरोत्पन्नः श्री चिन्मय देवो होता देववीरवर्मण्या तस्य धर्मपत्न्यायाः प्रतिभानाम्नी पत्न्याया अवर दम्पत्यो कायिक वाचिक मानसिक सर्वफलप्राप्त्यार्थे तस्य कुमारभ्यो आयुष्मान चन्दन नामधेयस्य कुमारभ्यो सर्व मङ्गल विधान पूर्वकं रत्यादि नवग्रह कोटि जन्मार्जित सर्व पाप क्रियार्थं धर्म अर्थ काम मोक्ष चतुर्वर्ग फलप्राप्त्यै च पूर्वकं श्री श्री इष्टदेवता कुलदेवता संतुष्टिकरणार्थै सर्व पितृलोकाय युधादिश निवारणार्थै कल्याण प्रत्ययपूर्वकं सीतारामाभ्यं भक्तराज हनुमंत देवताभ्यं सहितेन सकलवाहित देवता मंडल देवता चालीसा देवता पुरुष गोच्यादि अष्टाश्रम देवताभ्यं प्रीत्यर्थे प्रीति कामनाय गणपति द्वाविंश देवता देव ब्राह्मण अग्नि समिधो सर्वकर्म ब्राह्मण द्वारा सम्पादन पूर्वकम पूजनार्चनादि कर्म क्रियते। 108 श्री हनुमान चालीसा 108।